ఎల్గూ నమస్కార మై ఫుడ్ డ్యాన్స్ స్పిరిచువాలిటీ చాలా స్వాగత స్నేహితురే ఇవత్ నేను మహాలక్ష్మి కవచం హేకొడ్తీ బీ యాతరైతే మహాలక్ష్మి కవచం నోడో శ్రీ మహాలక్ష్మీ కవచం अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्रीछन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः इन्द्र उवाच समस्तकवचानां तु तेजस्वीकवचोत्तमम् आरोग्यं सत्यं त्वं ब्रूहि गीष्पते श्रीगुरुवाच महालक्ष्म्यास्तु कवच प्रवक्ष्यामि समासतः चतुर्दशसु श्लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्म उवाच शिरोमे विष्णुपत्नी च ललाटमामृतोद्भवा चक्षुषुषी विशालाक्षि श्रवणे सागराम्बुजा ग्रहणं पातु वरारोहा जिह्वा माम्नायारूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी मे जानकी पातु भुजौ भार्गवनन्दिनी बाहू द्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वराहि शक्तिनि देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसहोदरी इन्दिरा पातु जङ्घेमि पादौ भक्तनमस्कृता नमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मी हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जत्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामनावाप्नुयात् इति श्रीब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मीकवचं सम्पूर्णं श्रीमहालक्ष्मीदेव्यै नमः श्रीकृष्णार्पणमस्तु